नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। हरिः ओम। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। ओम नमो भगवते रामकृष्णाय। सर्वेषां हार्दं स्वागतम्। अत्र रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थाने संस्कृत दर्शन विभागे कार्यसत्रम् एकम् आयोजितम्। संस्कृत संभाषण कौशलम् इति। अस्मिन् कार्यसत्रे बहिः आगतानां अन्तर्जालमाध्यमेन उपस्थितानां अत्र साक्षात् वर्तमानानां च सर्वेषां हार्दं स्वागतं व्याहरामः। अस्माकं मध्ये उपस्थितः विद्यते विद्वद्वरः डॉक्टर गणेश्वरनाथ झा महोदयः, केंद्रीय संस्कृत विश्वविद्यालयस्य अगरतला परिसरात् एकलव्य परिसरात् आगतः अस्ति। महोदयस्य प्रीतिपूर्वकं हार्दं स्वागतं व्याहरामः। अस्मद्विभागस्य सम्मान्यः विद्वान् अध्यापकः डॉक्टर नीरज कुमार भार्गव महोदयः अपि उपस्थितः। महोदयस्यापि हार्दं स्वागतम्। अस्य शोध संस्थानस्य ब्रह्मचारी महाराजः विद्यते। महाराजस्य हार्दं स्वागतम्। इदं कार्यसत्रं वयं पवित्र वेद मंत्र पाठेन प्रारभामहे। वेद मंत्र घोषार्थमाहूयन्ते छात्राः। ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। ओम मेधा देवी जुषमाणा न आगात् विश्वाची भद्रासु मनस्यमाना त्वया जुष्टानुदमाना दुरुक्तान् बृहद्वदेम विदथे सुवीराः। त्वया जुष्टऋषिर्भवति देवि त्वया ब्रह्मा गतश्रीरुतत्वया। त्वया जुष्टश्चित्रं विन्दते वसुसानो जुषस्वद्रविणो न मेधे। मेधां म इन्द्रो ददातु मेधां देवी सरस्वती। मेधां मे अश्विना बुभावा धत्तां पुष्करस्रजा।
अप्सरासु च या मेधा गन्धर्वेषु च यन्मनः दैवीं मेधा सरस्वती सामा मेधा सुरभिर्जुषताग स्वाहा आमा मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगति जगम्या ऊर्जस्वती पयसा पिन्वमाना सामा मेधा सुप्रतीकाजुषन्ताम् ॐ शान्तिः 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 हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु। धन्यवादः छात्रेभ्यः। वाचां प्रयोगः कथं भवेत्, तत्र कौशलं कथम् आसादयितुं शक्यते इति विषयकम् इदं कार्यसत्रं वर्कशॉप। कानि पदानि प्रयोक्तव्यानि यथा वा प्रयोक्तव्यानि इत्यत्र अस्माकं वृद्धव्यवहारः। शिष्टानां प्रयोगः एव मानम्। केवलं सूत्रात् यत् प्राप्यते तदेव यः जानाति सः वाचं न जानाति इत्येव वक्तव्यं स्यात् महाभाष्यकाराणां मतेन। इष्टिं यः जानाति, शिष्टानां या इष्टिः तां यः जानाति स एव वाक्यप्रयोगे कुशलः भवितुमर्हति। अतः विदुषां वाचां श्रवणं भवेदादौ। श्रावं श्रावं शब्दसाधुत्वं शब्दप्रयोगकौशलं च अधिगच्छेम। न तथा इदं सुलभम्। अतएव भारविः पुण्यकर्मणाम् एव वाक्प्रयोगः सिद्ध्यति इति वदति सः। विविक्तवर्णाभरणा सुखश्रुतिः प्रसादयन्ति हृदयान्यपि द्विषां प्रवर्तते नाकृतपुण्यकर्मणां प्रसन्नगम्भीरपदा सरस्वती इति अवादीत्। अतः वयम् अस्माकं मध्ये व्याकरणे, न्याये, शास्त्रान्तरेषु च गभीरां गतिं प्राप्तवान् विद्वान् अस्ति गणेश्वरनाथ झा महोदयः। तस्मात् सकाशात् शिक्षामहे। यः जनः अत्यन्तं सभ्यः इति भवेत् तस्य वाक्कौशलम् अवश्यं स्यात्। सभ्यः इत्युक्ते सभायां योग्यः, सभायां यः साधुः। तादृशस्य जनस्य वाग्व्यवहारः एव मानं भवति। वचनं श्रुतमाख्याति इति उच्यते। वचनश्रवणात् ज्ञायते अनेन किं श्रुतं कियद्वा श्रुतम् इति। श्रुतम् इत्युक्ते विद्याभ्यासः तत्र लक्ष्यते। स एव सभ्यः। तत्रापि यदि कश्चन हृदि स्थितम् अर्थं यथायथं प्रकाशयितुं यदि शक्नुयात् सः सभ्यतमः। तेषु सभ्यतमेषु अपि वैशिष्ट्यं भजते यः अर्थगाम्भीर्यम् आवहति। अतएव उच्यते भवन्ति ते सभ्यतमा विपश्चितां मनोगतं वाचि निवेशयन्ति ये नयन्ति तत्राप्युपपन्न नैपुणाः गभीरमर्थं कतिचित् प्रकाशताम् इति एवं वदन्ति विद्वांसः। भारवेः वचनमिदं किरातार्जुनीये।
अतः इदं सर्वं मनसि संस्थाप्य अस्माकम् आचार्याणां यः आदेशः भगवतः पाणिनेः वृषोदरादीनि यथोपदिष्टम् इत्यत्र तत्सूचितं, तत्र च महाभाष्यकारेण सम्यगुपपादितं च शिष्टाः के इति। एवं भूतानां शिष्टानां व्यवहारं श्रावं वयमपि कौशलम् आसादयामः। हरदत्तः पदमञ्जर्याम् अवादीत्, रूपान्तरेण ते देवा विचरन्ति महीतले, ये व्याकरण संस्कार पवित्रित मुखा नराः। अतः वयम् अद्य प्रभृति वाक् प्रयोगम् अध्येतुं चेष्टामहे। अधुना अहम् अस्माकं नीरज भार्गवम् अनुरुन्धे गणेश्वर महोदयस्य परिचयम् अपि च एतादृशसत्रस्य प्रासङ्गिकताञ्च अधिकृत्य किञ्चित् वदतु इति। जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोः श्रुत्वा प्रणमामि मुहुर्मुहुः। नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे नमः। सर्वेभ्यः अत्र समुपस्थितान् संस्कृत दर्शन विभागस्य अध्यक्षान् पूज्यान् स्वामिनः प्रणम्य आचार्यान् गणेश्वरनाथ झा महोदयान् नमस्कृत्य प्रकृते विषये यथामति प्रोच्यते। आदौ आचार्याणां परिचयः। आचार्याः गणेश्वरनाथ झा महोदयाः मम मित्राणि भवन्ति, अथ च गुरुभ्रातरः भवन्ति। अस्माभिः सहैव वाराणस्याम् एकस्मादेव गुरोः एकस्मिन्नेव विश्वविद्यालये पठितमस्ति। मम अथ च गणेश्वरनाथ झा महोदयानां गुरवः आचार्याः पुरुषोत्तम त्रिपाठिनः आसन्। तेषां सकाशे अस्माभिः व्याकरणं पठितम्, अथ च जटाबाबा इति नाम्ना वाराणस्यां प्रसिद्धाः अस्माकं अपरे आचार्याः आसन्, दिव्यचेतन ब्रह्मचारिणः इति। तेपि अत्र आगताः। गणेश्वरनाथ झा महोदयस्य व्याकरणाध्ययने यथा कौशलम् अस्ति, न्याय अथ च अध्यापने कौशलम् अस्ति, तथैव न्यायशास्त्रस्य अध्ययने अध्यापने च यथा कौशलम् अस्ति, तथैव संस्कृतभाषा शिक्षणे अपि तेषां महत् कौशलम् अस्ति। तत् इत्युक्ते अस्मासु नास्ति तादृशं कौशलम्। वाराणस्याम् एके आचार्याः आसन्, वासुदेव द्विवेदिनः इति। तैः स्वगृहे एव एकः विद्यालयः सञ्चालितः, सार्वभौम संस्कृत विद्यालयः इति। तेषां गृहे एव आसीत्। पुनः पाठयितुं कोऽपि अध्यापकः तैः नैव स्थापितः आसीत्। सप्ताहं यावत् यः तत्र पठितवान् स एव तत्र पाठयति स्म। अतः तेषां तादृशं कौशलम् आसीत् यत् सप्ताहं यावत् यः तेषां समीपे पठति
सः संस्कृतं पाठयितुम् अपि समर्थः भवति। तत्र आचार्यैः गणेश्वरनाथ झा महोदयैः तत्र पठितमपि अस्ति, पाठितमपि अस्ति। मयापि तत्र पठितं किन्तु न पाठितं। यतोहि ये शास्त्राणि पठन्ति तेषां व्यवहारे अथवा शास्त्रप्रतिपादने तु संस्कृतभाषायाः प्रयोगे क्लेशः न भवति, किन्तु व्यवहारे महान् क्लेशः भवति। यतोहि व्यवहारे संस्कृतं न भवति, तस्मात् व्यवहारे संस्कृतस्य प्रयोगः कथं भवेत्, पुनः साधु प्रयोगः कथं भवेत्, तत्र कौशलम् आवश्यकं भवति। तदर्थं च एवं भूतानां कार्यक्रमाणां महती आवश्यकता भवति। यदि कोऽपि एवं वदति अस्माभिः तु व्याकरणं पठ्यते अथवा संस्कृतशास्त्राणि एव वयं पठामः, अतः अस्माकं कृते अस्य सत्रस्य का आवश्यकता, तर्हि एवं न चिन्तनीयम्। अस्माभिः तु वृत्तिः अपि प्राप्ता अस्ति, तथापि यूजीसी अस्माकं कृते इदम् इत्युक्ते तत् इदं ट्रेनिंग इत्युक्ते प्रशिक्षण कार्यक्रमः अवश्यं सम्पादनीयः, मासात्मकः प्रशिक्षण कार्यक्रमः भवति। मयैव अत्र आगत्य यादवपुर विश्वविद्यालये सम्पादितः अस्ति। भवान् कुत्रापि यदि प्राथमिक विद्यालये गच्छति, विश्वविद्यालये वा गच्छति, यत्र कुत्रापि वा गच्छति, अध्यापक पद प्राप्त्यनन्तरमपि प्रशिक्षणस्य आवश्यकता भवति। अधुनैव अस्माकं इत्युक्ते इलेक्शन् भवति, तदर्थं ये तत्र कार्यं कुर्वन्ति तेषां प्रशिक्षणकार्यक्रमः भवति। अतः कस्यापि विषयस्य अध्ययनानन्तरम् अपि तत्र प्रशिक्षणस्य अभ्यासस्य आवश्यकता भवति। भवन्तः व्याकरणं वा पठन्ति, वेदान्तं वा पठन्ति, यदि व्याकरणस्य सम्यक् ज्ञानं न स्यात्, वेदान्तस्य सम्यक् ज्ञानं न स्यात् चेदपि यदि कस्यचित् छात्रस्य अनुवादे कौशलम् अस्ति चेत् तेनापि स्वजीवने बहु किमपि उत्तमं कर्तुं शक्यते। यथा तत्र आलोकसेनः अस्ति, तस्य शोधविषयः अनुवादः एव अस्ति। कस्यचित् वङ्गग्रन्थस्य संस्कृतभाषायाम् अनुवादः क्रियते। अन्याः याः भाषाः सन्ति, आङ्ग्लभाषा अस्ति, तदर्थं जनाः कोचिङ्ग् कुर्वन्ति। तत्र 10,000 पैकेज् अस्ति। पुनः अमेरिकां गन्तुम् इच्छति चेत् तादृशम् आङ्ग्लभाषायाः ज्ञानम् अस्ति चेत् 1,00,000 यावत् पैकेज् अस्ति। अस्माकं सुखदेव महोदयः अस्ति न वा, तस्य 2 भ्रातरौ, एकः कनाडा मध्ये निवसति, एकः जापान मध्ये निवसति। दैहिल्यां तैः तत्रत्या भाषा ज्ञाता, ततः परं तत्र यत् कार्यं कर्तव्यमासीत् तद् ज्ञातं, तैः तत्र गतम्। अतः तादृशं संस्कृतभाषायाम् अपि अस्ति। समस्या का अस्ति, अस्माकं समीपे कौशलं न भवति चेत् अत्र तु किमपि कार्यं नास्ति इति वयं वदामः, किन्तु तथा नास्ति। यदि संस्कृतभाषायाः लेखने कथने अस्माकम् उत्तमं कौशलम् अस्ति चेत् तस्य जनस्य जीवने वृत्तेः समस्या तु कदापि न भविष्यति। किन्तु अस्माभिः तादृशं कौशलं सम्पादनीयम् अस्ति। तत्र किमपि उदाहरणम् अस्ति वा, किमपि प्रमाणम् अस्ति वा, तर्हि आचार्यः अपि प्रमाणम् अस्ति, अहमपि प्रमाणम् अस्मि। अहं
इत्युक्ते सुदूरग्रामे समुत्पन्नः यथामति श्रद्धया शास्त्रं पठितम् अत्र च मया जीविका प्राप्ता सम्प्रति पाठयामि। तथैव आचार्येणापि पठितम्, आचार्यः सम्प्रति पाठयति। एक वर्षात्मकः कालः अपि अस्माकम् अन्यथा न गतः। अध्ययनानन्तरमेव अस्माभिः वृत्तिः प्राप्ता, किन्तु अस्माकं मित्राणि 7 छात्राः आसन्। तेषु 2 केवलं परीक्षाकाले एव तैः पठनीयम् इति तेषां स्वभावः आसीत्, तैः अधुनापि वृत्तिः न प्राप्ता। किन्तु 5 छात्राः तथा आसन्, ये अधिकं वा न्यूनं वा पठन्ति स्म, तैः सर्वैः अपि वृत्तिः प्राप्ता अस्ति। तस्मात् अध्ययनं निष्फलं न भवति। यः सम्यक् श्रद्धया पठिष्यति तस्य जीवनम् उत्तमं भविष्यति इति अहं वक्तुं शक्नोमि। तस्मात् इदम् अभ्याससत्रं भवन्तः श्रद्धया शृण्वन्तु। अनेन भवतां संस्कृतलेखने अवश्यम् उपयोगः भविष्यति, पुनः तत्र दार्ढ्यम् आगमिष्यति, प्रयोगेषु कौशलं च आगमिष्यति। अहम् इत्युक्ते बहुधा छात्रेभ्यः पृच्छामि, ये शोधं कुर्वन्तः सन्ति तैः अपि तस्य प्रश्नस्य उत्तरं न दीयते कदाचित्। गम धातुः अस्ति, गम धातोः कर्मणि उत्तम पुरुषस्य प्रयोगं कः कर्तुं शक्नोति भवत्सु? गम्यते, गम्येते, गम्यन्ते, गम्यसे, गम्येथे, गम्यद्भे, गम्ये, गम्यावहे, गम्यामहे। गम्ये इत्यस्य वाक्ये प्रयोगं कश्चित् करोतु। आदौ कर्तरि ततः परं कर्मणि। इत्युक्ते लिख धातोः उत्तम पुरुषस्य एकवचनस्य कर्मणि प्रयोगं कुर्वन्ति। एवं प्रतिधातु इयं समस्या अस्ति। पठ धातोः उत्तम पुरुषे कथं प्रयोगः भविष्यति कर्मणि? यथा प्रथम पुरुषस्य प्रयोगः क्रियते तथैव प्रयोगः अस्ति। अहं त्वं मां गच्छसि, त्वं मां त्वया अहं गम्ये, अयमेव प्रयोगः अस्ति। अनेन रीत्या प्रथम पुरुषस्य प्रयोगः भवति। किन्तु भवद्भिः अनुवादः पठितः अस्ति, संस्कृतभाषा अपि पठिता अस्ति, किन्तु सम्प्रति अपि प्रयोगे क्लेशः अस्ति। तस्मात् कोऽपि चिन्तयति यत् का आवश्यकता, तर्हि आवश्यकता अधुनैव ज्ञाता अस्ति। त्वया अहं लिख्ये इत्येव प्रयोगः कार्यः, अन्यथा कथं प्रयोगः भविष्यति? तस्मात् अवश्यं शास्त्राणि पठित्वापि एतादृशानाम् अभ्याससत्राणाम् आवश्यकता भवति। किन्तु तदर्थमपि कश्चित् आचार्यः अपेक्षितः। तादृशं कौशलं सर्वेषु न भवति। सौभाग्यात् अस्माकं समीपे तादृशः आचार्यः अस्ति, गणेश्वरनाथ झा महोदयः। तस्य अत्रापि कौशलम् अस्ति। भवन्तः सप्ताहं यावत् 17 दिनाङ्कं यावत् अयं कार्यक्रमः प्रचलिष्यति। तत्र श्रद्धया पठन्तु। अवश्यम् अयम् अभ्यासः
भवतां महते कल्याणाय स्यात् इति अहं विभावयामि। अत्रैव उक्त्वा अहं विरमामि। नमः सर्वेभ्यः। धन्यवादः नीरजकुमार भार्गव महोदयाय। कृतः परिश्रमः कदापि निरर्थः न स्यादिति सुष्ठु प्रतिपादितं। श्रुतेन यत्नेन च वागुपासिता ध्रुवं करोत्येव कमपि अनुग्रहम् इति महाकविर्दण्डी। अस्तु, सम्प्रति वयं अनुरुन्ध्महे विद्वद्वरः गणेश्वरनाथ झा महोदयः अभ्याससत्रम् इदम् आरभताम् इति। श्री गुरुभ्यो नमः। परम पूज्यानां स्वामी चरणानां चरणारविन्दयोः सश्रद्धं साष्टांगं प्रणिपत्य उपस्थितानां विद्वद्वरेण्यानां भार्गव महोदयानां महाराजानां च चरणयोः सश्रद्धं नमस्कृत्य अत्र उपस्थितान् सर्वान् नवोदितान् विदुषश्च प्रणम्य पूज्यानाम् आज्ञया संभाषण विषये किंचित वक्तुम् उपक्रमे। भाषा प्रयोगः किमर्थं करणीयः तर्हि कश्चन वक्ता स्वात्मस्थान विचारान् परान् बोधयितुं शब्दान् प्रयुङ्क्ते। विचारस्य आदान प्रदानञ्च यथा संस्कृत भाषया भवति तद्वत् बंग भाषयापि कर्तुं शक्यते, अनया अन्यया भाषयापि कर्तुं शक्यते। तर्हि विशिष्य संस्कृतेनैव संस्कृत भाषयैव विचारस्य आदान प्रदानं किमर्थं करणीयम् इति प्रश्नः। वस्तुतः अस्य प्रश्नस्य समाधानं भगवता भाष्यकृता पस्पसाह्निके प्रदत्तं वर्तते। समानायाम् अर्थावगतौ शब्देन च अपशब्देन शास्त्रेण धर्म नियमः क्रियते। यद्यपि अपभ्रंशेनापि अर्थावगतिः भवति, साधु शब्देनापि अर्थावगतिः भवति, किंतु शास्त्रेण धर्म नियमः क्रियते साधुभिरेव भासितव्यम्। किंच भर्तृहरिणापि वाचकत्वा विशेषेपि नियमः पुण्य पापयोः। संस्कृत भाषया यदि वाग्व्यवहारः क्रियते तदा संस्कृत भाषायां प्रयुक्तः शब्दः अस्माकं कृते कमपि अपूर्वं जनयति। तेन च अपूर्वेण अस्माकं सौभाग्य वृद्धिः जायते। अस्माकं ये गुरवः आसन्, संस्कृतं ये आदौ पाठितवन्तः, तेषां वचनमासीत् यन्मुखेन भवान् आओ जाओ इति निगद्यते तन्मुखेन गच्छ आगच्छ इति कथं नोच्यते। आओ जाओ इत्यत्र द्वौ वर्णौ स्तः, तद्वदेव व्यञ्जनं विहाय गच्छ आगच्छ अत्रापि अक्षरौ इत्युक्ते स्वरवर्णौ, द्वौ एव स्वरवर्णौ अत्रापि स्तः। तर्हि यन्मुखेन आओ जाओ इति निगद्यते
तन्मुखेन गच्छ आगच्छ इति कथन उच्यते? संस्कृत भाषा अतीव सरला। भवत्सु एतादृशः कश्चन अस्ति यत् एकमपि संस्कृत वाक्यं न जानीयात् सः, तादृशः कश्चन अस्ति अत्र? अत्यन्तं नवीनः यः सद्य एव अत्र प्रवेशं लब्धवान् स्यात् कोऽपि अस्ति? कः एवं आत्मानं जानाति अहं संस्कृते, मम संस्कृते वा अभ्यासः नास्ति, अहं सम्यक्तया संस्कृतं वक्तुं न शक्नोमि? कः अस्ति? अस्ति चेत् चिन्ता मास्तु, इदानीमेव अहं प्रयोगं कारयामि। अस्ति कश्चन यस्य क्लेशः भवति संस्कृतं? आगच्छतु अत्र। एते महोदयाः सन्ति, एतेषां क्लेशः भवति, अहं संस्कृतभाषायां वक्तुं न शक्नोमि इति आचार्याणां क्लेशः वर्तते। इदानीमेव अहं प्रयोगं कारयामि। गन्त्री इत्युक्ते यानं गच्छति खलु? गच्छति, आगच्छति, वनेपि गच्छति, एवं खलु? अहम् आदौ संस्कृते वदामि, भवान् हिन्द्यां वक्ष्यति। गन्त्री गच्छति, गाड़ी जाती। गाड़ी जा रहा है। गन्त्री गच्छति, इदानीं संस्कृतेन सहितं हिंदी भाषा उच्यताम्। गन्त्री गच्छति, गाड़ी जाती। गंत्री गच्छति, गाड़ी आती। अग्रे गच्छति, आगे जाती। अग्रे गच्छति, आगे याति। पृष्ठे गच्छति, पीछे जाती। पृष्ठे गच्छति, पीछे याति। वक्रम गच्छति, टेढ़ी जाती। वक्रम गच्छति, टेढ़ी याति। सरलम गच्छति, सीधी जाती। सरलम गच्छति, सीधी याति। गंत्री गच्छति, गाड़ी जाती। गंत्री गच्छति, गाड़ी याति। इतः गच्छति, यहाँ से जाती। इतः गच्छति, यहाँ से जाति। ततः गच्छति, वहां से जाती। ततः गच्छति, वहां से जाति। उतः गच्छति, कहाँ से जाती। उतः गच्छति, कहाँ से याति। गंत्री गच्छति, गाड़ी जाती। गंत्री गच्छति, गाड़ी याति। वने गच्छति, वन में जाती। वने गच्छति, वन में जाति। नगरे गच्छति, नगर में जाती। नगरे गच्छति, नगर में जाति। ग्रामे गच्छति, गांव में जाती। ग्रामे गच्छति, गांव में जाति। गंत्री गच्छति, गाड़ी जाती। गंत्री गच्छति, गाड़ी याति। ऊपरी गच्छति, ऊपर जाती। ऊपरी गच्छति, ऊपर जाति। नीचे ही गच्छति, नीचे जाती। नीचे ही गच्छति, नीचे जाति। गंत्री गच्छति, गाड़ी जाती। गंत्री गच्छति, गाड़ी जाति। अवगमः भाषा अर्थस्य अवगमः भवतां जातो न वा? कियती सरला इयं संस्कृत भाषा वर्तते। अस्यां भाषायां कियत् सारल्यम् अस्ति पश्यन्तु। एते महोदयाः सद्यः इदानीम् आगत्य अवदन् तत्र 30 नूतनाः शब्दाः आसन्। केचन अव्यय शब्दाः, केचन काश्चन विभक्तयः, केचन सुबन्त शब्दाः, केचन तिङन्त शब्दाः। एते महोदयाः अत्र आगताः, एतैः तादृशाः शब्दाः प्रयुक्ताः। अतः काठिन्यं नास्ति। अस्माकं शास्त्रे यथा अन्ये सिद्धान्ताः वर्तन्ते तद्वत् सत्कार्यवाद सिद्धान्तोऽपि अस्ति। सत्कार्यवादः इत्यस्य कार्यं स्वोत्पत्तेः प्राक् स्वकारणे एव सूक्ष्मरूपेण तिष्ठति। कारणव्यापारेण च तस्य कार्यस्य अभिव्यक्तिः भवति। कार्यं तु पूर्वतः स्वकारणे सूक्ष्मरूपेण अवस्थितं वर्तते एव। अतः भवन्तः सर्वेपि संस्कृतं वक्तुं समर्थाः सन्ति। तादृशः अत्र कोऽपि छात्रः न वर्तते यः संस्कृते वक्तुं समर्थः न स्यात्। केवलं कारणव्यापारः अपेक्षते। यदा कारणव्यापारः भवति चेत् भवताम् अन्तःकरणे स्थिता वाणी स्फुटरूपेण स्फुटतया प्रकाशयिष्यते। अतः पूज्यानां स्वामिचरणानाम् आशीर्वचोभिः
कृपया च अस्मात् दिनात् आरभ्य 17 दिनांक पर्यन्तं वयं संस्कृत भाषायाः अभ्यासं करिष्यामः। नूनं मम दृढीयान् विश्वासः वर्तते यत् न केवलं सामान्य तिङन्त रूपाणि भवन्तः ज्ञास्यन्ति अपितु सन्नन्त रूपाणि, यङन्त रूपाणि, यङ्लुगन्त रूपाणि, किञ्च कर्तृवाच्यं, कर्मवाच्यं, भाववाच्यं, कर्मकर्तृवाच्यं यथा शास्त्रे प्रतिपादितं वर्तते तद्वत् भवन्तः ज्ञातुं समर्थाः भविष्यन्ति इति मम विश्वासः वर्तते। अतः आचार्याणाम् आज्ञया इदानीम् अभ्याससत्रम् आरभ्यते। 10 लकाराः सन्ति, भवन्तः जानन्ति खलु? 10 लकाराः। 10 लकाराणां नामानि भवत्सु के न जानन्ति? चिन्ता न करणीया, अहं सद्यः बोधयामि। के सन्ति येषां 10 लकाराणां नाम ज्ञातं न वर्तते? सर्वेषाम् अस्ति? के 10 लकाराः भवन्तः वदन्तु। भवन्तः वदन्तु। भवन्तः पृष्ठे पृष्ठे के 10 लकाराः सन्ति? क्रमेण अहं बोधयामि। भगवतः पाणिनेः अष्टाध्याय्यां महेश्वर सूत्राणि सन्ति। आदिमं सूत्रं किं, प्रथमं सूत्रं किमस्ति? अ इ उण्। ततः 3 अक्षराणि स्वीकुर्मः। अ इ उ। अग्रिमं सूत्रं वर्तते रिल् रिक् इति द्वितीयं सूत्रमस्ति। रील् रि इत्यनयोः सवर्णसंज्ञा भवति, अतः प्रथमोपस्थितत्वात् ऋकारं स्वीकुर्मः। रि तर्हि इमे 4 वर्णाः जाता। लकार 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 इत्या 10 लकारेषु ल ल ल अयं ध्वनिः श्रूयते न वा? अतः अत्र ल इति लिखामः। लकारेषु केचन लकाराः टितः वर्तन्ते, केचन लकाराः ङितः वर्तन्ते। टित् इत्युक्ते टकारः इत् यस्य असौ टित्। अत्र एवं टकारः योजनीयः। तदनन्तरम् इमे 4 वर्णाः क्रमशः योजनीयाः। तर्हि अत्र यदि अकारं योजयामश्चेत् किं भवति? लट्। इकारं योजयामश्चेत्, उकारं योजयामश्चेत्, ऋकारं योजयामश्चेत्, तदनन्तरं पुनः लट् लिट् लुट् लृट् एवं खलु। एकः वर्तते एकारः। एकारं योजयामश्चेत् लेट्। अत्र लेट् लकारस्य प्रयोगः प्रायः
प्रायः इत्युक्ते वेदे एव भवति, लोके न भवति। तर्हि कति टित् लकाराः जाताः? लट्, लिट्, लुट्, लृट्, लेट्। तदनन्तरं ङित् लकाराः। ङित् लकारेषु अपि अत्र ट इत्यस्य स्थाने ङकारः योजनीयः। तदनन्तरं ल अ ङ इत्युक्ते लङ्, लङ् लकारः, लिङ् लकारः, लुङ् लकारः, लृङ् लकारः, एवं खलु। तर्हि लट्, लिट्, लुट्, लृट्, लेट्, लोट्। लोट् लकारस्यापि प्रयोगः भवति। लोट् लकारस्य प्रयोगः इत्युक्ते अत्र ओकारः योजनीयः। यथा अस्माकं पाणिनिसूत्रं वर्तते तद्वत् तत्र ये विद्यमानाः अचवर्णाः तेषु काञ्चन अचवर्णान् आदाय लकाराणां ज्ञानं कर्तुं शक्यते। इत्युक्ते आहत्य किम् आगतं? षट् टितः लकाराः वर्तन्ते, तेषु षट्सु लकारेषु लेट् लकारस्य प्रयोगः वेदे भवति। अवशिष्टाः पञ्च टितः लकाराः वर्तन्ते, तेषां लकाराणां प्रयोगः लोके भवति, एवं खलु। तर्हि टितः लकाराः कति संजाताः? षट्। के लट्, अहम एकम एकम वदामि। लट्, लिट्, लुट्, लृट्, लेट्, लोट्, एते षट् लकाराः टितः वर्तन्ते। तेषु पंचमस्य लकारस्य प्रयोगः छन्दस्येव भवति, वेदे एव भवति। तर्हि लोके पंचानां टितां लकाराणां प्रयोगः लोके भवति। अवगतं खलु? तदनन्तरं चत्वारः ङितः लकाराः वर्तन्ते। अत्र टकारस्य स्थाने ङकारं योजयामश्चेत् ङित् लकाराणां स्वरूपम् आगमिष्यति। ल अ न इत्युक्ते लङ्, ल अ ङ इत्युक्ते लिङ्, ल अ ल उ ङ इत्युक्ते ल रि ङ इत्युक्ते लृङ्। तर्हि लङ्, लिङ्, लुङ्, लृङ्। तदनन्तरं लिङ् लकारस्य भेदः वर्तते। आशीर्लिङ् लकारः, विधिलिङ् लकारः, एवं खलु। सः भेदः अस्ति, किन्तु लिङ् लकारस्तु एक एव। इदानीं 10 लकाराः अस्माभिः ज्ञाताः। के 10 लकाराः? क्रमेण येषां स्मरणे न वर्तते 10 लकाराः, येषां स्मरणे न सन्ति, तेऽपि इदानीं इमानि अक्षराणि बुद्धौ संस्थाप्य 10 लकाराणां सरलतया स्मरणं कर्तुं शक्नुवन्ति। तर्हि के 10 लकाराः सन्ति? केवलम् इमानि अक्षराणि। एतावत्पर्यन्तं टितः लकाराः, तदनन्तरं ऋकारपर्यन्तं ङितः लकाराः वर्तन्ते। तर्हि 10 लकाराः भवन्ति। तर्हि लट्, लिट्, वेगेन वदन्तु। के 10 लकाराः? तर्हि इमे 10 लकाराः वर्तन्ते, एवं खलु। इदानीं येषु 10 लकारेषु मध्ये लट् लकारस्य प्रयोगः
वर्तमाने अर्थे भवति। यदा वर्तमान कालस्य क्रिया बोधनीया भवेत् तदा वयं लट लकारस्य प्रयोगं कुर्मः। एवं खलु? अनुवाद कर्मणि इत्युक्ते अनुवाद कार्ये कस्य छात्रस्य गतिः नास्ति, हस्तम् उत्थापयतु शीघ्रं, कालः अल्पीयान् वर्तते, नास्ति। इदानीं लट् लकारस्य प्रयोगः कुत्र भवति? वर्तमान काले। अस्य धातोः षट्सु प्रसिद्धेषु षट्सु लकारेषु रूपम् अस्ति, स्तः, सन्ति, असि, स्था, स्था, अस्मि। लृट् लकारे भविष्यति, विधिंग लिंग लकारे स्यात्, लंग लकारे लृंग लकारे अत्र 10 निमेषेषु 10,000 वाक्यानि भवन्तः ज्ञास्यन्ति। 10 निमेषेषु 10,000 रूपाणि भवन्तः ज्ञास्यन्ति। अहं हिन्द्यां वक्ष्यामि, भवन्तः संस्कृते स्वयमेव वक्तुं शक्ष्यन्ति। त्रीणि लिंगानि भवन्ति, भवन्तः जानन्ति। पुल्लिंगम, नपुंसकलिंगम। अत्र पूर्वं पुल्लिंगे वाक्य प्रयोगं पश्यामः।
अत्र पश्यन्तु, कुशली इत्यस्य अर्थः कुशल से, कुशली इत्यस्य अर्थः कुशल से। तर्हि आप कुशल से हैं, तर्हि आप इत्यस्य संस्कृतं किं भवति? भवान्। एवं खलु? अत्र किं द्रष्टव्यं? भवान् इति कर्तृबोधकं पदं वर्तते। तर्हि भवान् इति कुत्रत्यः कर्ता? प्रथम पुरुष एकवचनस्य। तर्हि क्रियापि कुत्रत्या भविष्यति? प्रथम पुरुष एकवचनस्य। तर्हि आप कुशल से हैं इत्यस्य अनुवादः भवान् कुशली वर्तते। कथं? भवान् कुत्रत्यः कर्ता अस्ति? तर्हि क्रियापि कुत्रत्या भविष्यति? प्रथम पुरुषे एकवचने किमस्ति? वर्तते। तर्हि भवान् कुशली वर्तते। वह कुशल से है। सह, वह इत्यस्य संस्कृतं सह। सह कुत्रत्यः कर्ता अस्ति? क्रियापि कुत्रत्या भविष्यति? तर्हि प्रथम पुरुष एकवचने किं रूपम् अस्ति? वर्तते। तर्हि वह कुशल से है इत्यस्य संस्कृतं, वे दोनों कुशल से हैं। महाराज जी, तौ कुशलिनौ वर्तेते, वे सब कुशल से हैं। आप सब कुशल से हैं। आप सब कुशल से हैं। तुम कुशल से हो। त्वम, अत्र क्रीडा अस्ति, यथा गेम भवति खलु तद्वत् वर्तते। त्वम कुशली, अत्र इदं द्रष्टव्यं। त्वम इति मध्यम पुरुष एकवचनस्य कर्तृपदमस्ति चेत् क्रियापि मध्यम पुरुष एकवचनस्य भविष्यति। एवं खलु? तो तुम कुशल से हो, तुम दोनों कुशल से हो, तुम सब कुशल से हो, मैं कुशल से हूं, हम दोनों कुशल से हैं, हम सब कुशल से हैं, राम कुशल से है, राम और कृष्ण दोनों कुशल से हैं, राम कृष्ण और श्याम कुशल से हैं, वर्तन्ते। तरी मैंने कहा था 110 वाक्य सीखेंगे, अभी कितने हुए? 1 2 3 4 5 6 और 7 8 9 10 11 12 वाक्य ही हुए ना। इसके आगे इदानीं वर्तते इति वर्तमान कालस्य क्रियापदम् आसीत् खलु। इदानीं भविष्य कालस्य वर्तते इत्यस्य स्थाने भविष्यति, भविष्यतः, भविष्यन्ति, भविष्यसि, भविष्यथः, भविष्यामि, भविष्यावः, भविष्यामः। वर्तते इत्यस्य स्थाने अस्ति, अस्तः, सन्ति। एतस्य क्रियापदस्यापि प्रयोगं कर्तुं भवन्तः शक्ष्यन्ति। अतः लिट् लकारे भविष्यति वह कुशल से होगा, वह कुशल से होगा, वे दोनों कुशल से होंगे, वे सब कुशल से होंगे, आप कुशल से हैं, आप कुशल से होंगे, आप दोनों कुशल से होंगे,
आप सब कुशल से होंगे। आप सब कुशल से होंगे। तू कुशल से होगा। तुम दोनों कुशल से होगे। तुम सब कुशल से होगे। मैं कुशल से होऊंगा। हम दोनों कुशल से होंगे। हम सब कुशल से होंगे। तर्हि इदानीं पुनः कति रूपाणि वर्धितानि? द्वादश। तर्हि 12 प्लस 12 इत्युक्ते 24। तदनन्तरम् इदानीं स्यात्, वह कुशल से हो, संभावनाया वह कुशल से हो। इदानीं निश्चितं नास्ति सः कुशली वर्तते न वा इति निश्चितं नास्ति। सः कीदृशः? तर्हि सः कुशली स्यात्, वह कुशल से हो, संभावनाया। तर्हि स्यात्, स्याताम्, हाँ, वह कुशल से हो। वे दोनों कुशल से हो। वे सब कुशल से हो। तुम कुशल से हो। तुम दोनों कुशल से हो। तुम सब कुशल से हो। यूयम अस्ति क्रियापदम मध्यम पुरुष बहुवचनस्य वर्तते। मैं कुशल से हूं। हम दोनों कुशल से हों। हम सब कुशल से हों। इदानीं लंग लकारस्य आसीत्, आस्ताम्, आसन्, आसी, आस्तम, आस्त, आसम, आस्व, आस, वह कुशल से था। वे दोनों कुशल से थे। वे सब कुशल से थे। आप कुशल से थे। आप दोनों कुशल से थे। आप सब कुशल से थे। वह तुम कुशल से थे। तुम दोनों कुशल से थे। तुम सब कुशल से थे। मैं कुशल से था। हम दोनों कुशल से थे। हम सब कुशल से थे। इदानीं लृंग लकारस्य हेतु हेतु मतोर लृंग, हेतु हेतु लिंग लकारोपि भवति, हेतु हेतु मद्भावे लृंग लकारोपि भवति। तर्हि इदानीं अभविष्यत्, अभविष्यत्, अभविष्यताम्, अभविष्यन्, अभविष्यः, अभविष्यतम्, अभविष्यता, अभविष्यम्, अभविष्याव, अभविष्यामः। आप कुशल से होते तो रामकृष्ण मिशन में आते। एवं वाक्य प्रयोग भवति खलु। आप कुशल से होते तो मेरे घर आते। इदानीं केवलम आप कुशल से होते एतस्य हिंदी वाक्यस्यैव अनुवादः भवतु। आप कुशल से होते किं भविष्यति? आप दोनों कुशल से होते। आप सब कुशल से होते।
तुम वह कुशल से होता तो पढ़ने आता, तरही पठितुम आगमिष्यत्। तुम दोनों कुशल से होते, तुम दोनों कुशल से होते, तुम दोनों, तुम सब कुशल से होते, मैं कुशल से होता तो पढ़ता, तरही अपठिष्यम्। मैं कुशल से होता तो बोलता, अपदिष्यम्। मैं कुशल से होता तो लिखता, हम दोनों कुशल से होते तो गाते, गाते अगास्यत् तर्हि आवाम अस्ति, कर्तृपदम उत्तम पुरुष द्विवचनस्य वर्तते, तर्हि क्रियापदमपि उत्तम पुरुष द्विवचनस्य भविष्यति। तर्हि हम दोनों कुशल से होते तो गाते, हम सब कुशल से होते पढ़ते, अपठिष्याम एवं खलु। तर्हि लट लकारः, लृट् लकारः, लंग लकारः, लिंग लकारः, लृंग लकारः। कति लकारः जातः? पंच लकारः। एकस्मिन् लकारे कति क्रियापदानि भवन्ति? न अत्र नव, कर्तृपदं द्वादश एवं खलु। तर्हि पंच लकारेषु कति क्रियापदानि अभवन्? पंचचत्वारिंशत्। तर्हि पंचचत्वारिंशतः वाक्यानाम् अभ्यासः भवतां जातः एवं खलु। इतने देर में कितने वाक्यों को आपने अभ्यास किया? 45। अब प्रश्न होगा, आपने कहा था 110, ये तो अभी 45 हुआ ना। तो पुल्लिंगे भवति पंचचत्वारिंशत् वाक्यानि एवं खलु। इदानीं स्त्रीलिंगे किंचित रूप परिवर्तनं वर्तते। स्त्रीलिंगे कुशलिनी, कुशलिन्यौ, कुशलिन्यः। अत्र रूप परिवर्तनं न भवति। स्त्रीलिंगे पुल्लिंगे च युष्मदस्मत् शब्दस्य रूप परिवर्तनं न भवति। स्त्रीलिंगेपि त्वं, पुल्लिंगेपि त्वं, नपुंसकलिंगेपि त्वं। तर्हि इदानीं स्त्रीलिंगे अभ्यासं कुर्मः। काचित् बाला वर्तते, माता वा वर्तते, तां मातरम् उद्दिश्य वयं वदामः वह कुशल से है ना, वह कुशल से है। आप कुशल से हैं।
वे दोनों स्त्रीलिंग है, वे दोनों कुशल से हैं। आप दोनों कुशल से हैं। आप सब कुशल से हैं। वे सब कुशल से हैं। तुम कुशल से हो। तुम दोनों कुशल से हो। तुम सब कुशल से हो। मैं कुशल से हूं, काचित माता वदति, मैं कुशल से हूं, बेटा तुम कैसे हो? हम दोनों कुशल से हैं। हम सब कुशल से हैं। वह कुशल से होगी। भविष्यति, सा कुशलिनी भविष्यति। आप कुशल से होंगी। वे दोनों कुशल से होंगे। वे सब कुशल से होंगे। आप दोनों कुशल से होंगे। आप सब कुशल से होंगे। स्त्रीलिंगे। आप सब कुशल से होंगे। भवत्यः कुशलिन्यः भविष्यन्ति। तुम कुशल से होगी। तुम दोनों कुशल से होगी। तुम सब कुशल से होगी। मैं कुशल से होंगी। हम दोनों कुशल से होंगे। हम सब कुशल से होंगे। वह कुशल से हो। संभावनायाम स्यात् स्याताम सिहु। वह कुशल से हो। काचित माता अस्ति भवान स्वकीयं मित्रं पृच्छति। माता कथम अस्ति? भवतां मित्रं 6 मासेभ्यः गृहं न गतवत् वर्तते। सः कथयति वह कुशल से होगी। संभावनाया तर्हि स्यात्, वह कुशल से होगी। हो, वे दोनों कुशल से हो। वे सब कुशल से हो। आप कुशल से हो। आप दोनों कुशल से हो। आप सब कुशल से हो। तुम कुशल से हो। तुम दोनों कुशल से हो। तुम सब कुशल से हो। मैं कुशल से हूं। हम दोनों कुशल से हो। हम सब कुशल से हो। वह कुशल से थी। वे दोनों कुशल से थे। वे सब कुशल से थी। आप कुशल से थी। आप दोनों कुशल से थी। आप सब कुशल से थी। तुम कुशल से थी। तुम दोनों कुशल से थी।
तुम सब कुशल से थी, मैं कुशल से था, हम दोनों कुशल से थी, हम सब कुशल से थी। वह कुशल, माता कुशल से होती तो आती। आप दोनों कुशल से होती तो आती। आप दोनों कुशल से होती, स्त्रीलिंगे तो हाँ हाँ हाँ, आप सब कुशल से होती तो पढ़ाती। हाँ, पढ़ाती, अपाठ। हाँ, वह कुशल से होती तो बोलती। अपदिश्य, वे दोनों कुशल से होती तो गाती। वे सब कुशल से होती तो देखती। अद्रक्ष्यन, अद्रक्ष्यत, अद्रक्ष्यताम, अद्रक्ष्यन। वे सब कुशल से होती तो देखती। तुम कुशल से होते तो बोलते। तुम दोनों कुशल से होते तो पढ़ते। तुम सब कुशल से होते तो लिखते। तुम सब, मैं कुशल से होता तो जाता। हम दोनों कुशल से होते तो जाते। हम सब कुशल से होते तो आते। एवं खलु तर इदानीं कति रूपाणि जातानि? अत्रापि 45। 45 इक्वल टू 45, 45 प्लस 45 इक्वल टू, अत्र पश्यन्तु, इमानि त्रीणि रूपाणि प्रतिलकारम् अधिकानि सन्ति। सा, ते, ताः, स्त्रीलिंगे, पुल्लिंगे, सः, तौ, ते। तर्हि यदि एकस्मिन् लकारे त्रीणि रूपाणि अधिकानि भवन्ति तर्हि पञ्चलकारेषु 15, तर्हि 90 प्लस 15 कियत् अभवत्? 7500। 105, 105। फिर भी अभी 5 कम रहा। अतः इदानीं नपुंसकलिंगे, नपुंसकलिंगेपि प्रयोगः भवितुमर्हति खलु। नपुंसकलिंगे यदि प्रयोगं कुर्वन्ति चेत् इतोपि 45 रूपाणि वर्धितानि भविष्यन्ति। तर्हि आहत्य 105 प्लस 45 150। इदानीं 50,000 रूपाणि वाक्यानि भवन्तः ज्ञातवन्तः। केवलम् अभ्यासः अपेक्षते। अस्ति केषाञ्चित् संदेहः? आप लोगों में किसी का संदेह है? संस्कृते वदन्तु, एवं न कर्तव्यम्। इदानीं
शब्दम उच्चार्य वक्तव्य। भाषा शिक्षणार्थम न वयम आनंदार्थम अत्र प्रातः काले आगच्छामः, अतः आनंदः ग्राह्यः। एंजॉय कीजिए। मनसि एवं न संस्थापनीयम्, ओहो संस्कृत कक्षा अस्ति चेत् क्लेशः भविष्यति, रूपाणां कंठस्थीकरणम् आवश्यकं तथा न। तर्हि ज्ञातवन्तः कति वाक्यानि ज्ञातवन्तः 50,100 150 वाक्य 150 150 वाक्यों को आपने जाना। इसको अपने व्यवहार में आज से एक मित्र दूसरे मित्र से मिले, भवान कुशली अस्ति, स उत्तरम दास्यति अहम कुशली वर्ते, भवान कुशली अस्ति आगच्छतु। तत्र गच्छतु, ततः आगच्छतु, पृच्छतु। भवान कुशली अस्ति? यत् जैसे प्रश्न पूछते, भवान कुशली अस्ति एवं भवान कुशली अस्ति? हम कुशली वर्ते। हाँ साधु। भवान कथम अस्ति? भवान कथम अस्ति? वाक्यम अतः विचिन्त्य वक्तव्य। पुनः भवान वदतु। भवान कथम अस्ति? कुशली वर्ते। अत्र माता कुशलिनी वर्तते। माता कुशलिनी वर्तते। यन्त्रे माता कुशलिनी वर्तते। लङ्लकारे माता कुशलिनी। माता कुशलिनी आसीत्। माता कुशलिनी आसीत्। साधु। अच्छा, एवं तर्हि अस्तु, पुनः श्वः मिलामः। आप लोगों को कठिन, किसको किसको कठिन लगा हाथ उठाइएगा। आप लोगों को कठिन लगा? संस्कृत भाषा कठिना अस्ति? नास्ति, सरला वर्तते। सा भाषा मातृवत अस्ति, माता अस्ति। माता कदापि कठिना न भवति, सा अतीव सरला, सदा एव स्वपुत्रान् उपकरोति। अतः संस्कृत भाषा अस्माकं मातृभाषा वर्तते। भगवत्याः शारदायाः भाषा वर्तते। अतः नूनमेव अस्मान् उपकरिष्यति इयं भाषा। एवं तर्हि श्वः पुनः मिलामः। अस्तु। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। शारदां प्रणमाम्यहम्।